नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिष्शुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः इति श्लोकः। तत्र शुचिश्रवाः इति शुचींषि श्रवांसि नामानि श्रवणीयानि नामानि अस्य इति शुचिश्रवाः इति शुद्धनामानि इति विषये किञ्चित् चर्चितं गतदिने। अद्य अमृतः इति नाम्नः उपरि चर्चा करणीया। न विद्यते मृतं मरणम् अस्य अमृतः, अस्य मरणं नास्ति इति अमृतः, अजरो अमरः एषः इति श्रुतिः अपि अस्ति। पुनः शाश्वतः इति अपि तदग्रे शश्वतश्चासौ स्थाणुश्चेति शाश्वतस्थाणुः इति। शाश्वतस्थाणुः, स्थाणुः इत्युक्ते स्थिरः, कश्चन स्थिरः इति। शश्वतः स्थाणुः स्थिरः भवति, सर्वदा एषः स्थिरः भवति इति। यथा कश्चन राजा अधिकारे आगच्छति, कश्चन निर्गच्छति, एवं तत्र नास्ति, सः एव सर्वदा स्थाणुः स्थिरः भवति सर्वदा इति शश्वत् स्थाणुः। पुनः वरारोहः इति शब्दः किं वदति? वर आरोहो अंको अस्य इति। वर आरोहो अंको अस्य इति वरारोहः। वरम इत्युक्ते श्रेष्ठम तस्य अंके भवति इति। उसके अंक में, उसके गोद में श्रेष्ठ चीज रहता, वरारोहः। पुनः महातपाः इति अग्रे आगच्छति। एवं तत्र नामानि सन्ति। अधुना अमृतम् इति एकवारं कोशे किमपि लभ्यते वा पश्यामि। अमृत अमृतं नपुंसकलिङ्गे अपि शब्दः अस्ति। मृ भावे तः नास्ति मृतं मरणं यस्मात् तत् तत्पायिनां मरणाभावात् यस्य तथात्वम्। इसको जो पीते हैं उसको मरण नहीं होता है, इसीलिए उसको अमृतत्व। समुद्रोद्भव देव भक्ष्यामरत्व जनक द्रव्य विशेषः। समुद्रोद्भव भक्ष्यामरत्व, समुद्र उद्भव भक्ष्य अमरत्व जनक द्रव्य विशेषः। यदा पृथुराज भयेन पृथ्वी गौर्भूता, जब पृथुराज के भय से पृथ्वी गो हो जाती है, तदा देवाः इंद्रम वत्सम कृत्वा, देव सारे देवता हैं, इंद्र को वत्स करके हिरण्मय पात्रे अमृत रूप हिरण्मय एकस्मिन् पात्रे अमृत रूपम पयो दुदूहन, अमृत रूप पयो पय का दोहन किया। तत्तु दूर्वास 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 शापात समुद्र मध्यम गतम।
ओहो, तब दूर्वास के शाप से कारण वो समुद्र के बीच में चला गया। पश्चात समुद्र मथने अमृत पूर्ण कलशम कलशम गृहीत्वा धन्वन्तरि रुत्थितः अमृतपूर्ण कलशम गृहीत्वा धन्वन्तरि रुत्थितः इति भागवते भारतभागवते इति अस्ति। इत्युक्ते आदौ पृथुराज्ञः पृथुराजभयेन पृथ्वी गोर्भूता। तदा देवाः इन्द्रं वत्सं कृत्वा हिरण्मयपात्रे अमृतरूपं पयो दुदूहन् पयः दुदूहन् इत्युक्ते तत्र दोहनं कृतवन्तः। तत्तु दूर्वासशापात् समुद्रमध्यं गतः। पश्चात् समुद्रमथने अमृतपूर्णकलशं गृहीत्वा धन्वन्तरिरुत्थितः इति भारते। तत्पर्यायः पीयूषं पीयूषं सुधा इत्यमरः। सुधा पीयूषम् इति पीयूषम् इति तट्टीक सारस सुंदरी निर्जरम समुद्र नवनीतकम समुद्र नवनीतकम समुद्र के नवनीत है बटर सर्वं मथनं कृत्वा नवनीतम् उत्पद्यते तथैव समुद्र नवनीतकम् अस्ति अमृतम् इति शब्दरत्नावली जलं धृतं यज्ञशेषद्रव्यम् अमृतम् इति उच्यते। यज्ञशेषद्रव्य जलमपि अमृतम् इति उच्यते। अयाचित वस्तु अमृत इति मुक्तिः अमृतम् इति मेदिनी कोशः वदति। दुग्धम् अमृतम् औषधम् अपि अमृतम् विष विषसामान्यं वत्स वत्सनाभः पारदः इति राजनिर्घण्ट। अन्नं धनं स्वर्णं भक्षणीय द्रव्यं हृद्यं स्वादुद्रव्यम् इति हेमचन्द्रः। अमृतस्य विषये एतावत् सर्वम् अस्ति। अमृतः पुल्लिङ्गे अपि शब्दः अस्ति। मृ धन्वन्तरिः इति अमृतः इति धन्वन्तरेः नाम अस्ति। धन्वन्तरिः देवता इति मेदिनी देवता इत्यपि अस्ति। पुनः वाराही कन्दः वनमुद्गः इति राजनिर्घण्टः। किमपि सस्य विषये अस्ति। वाराही कन्दः वनमुद्गः सुन्दरः इति हृद्यः अतिहृद्यः जो सुंदर है। पुनः अतिहृद्यः इति भरतधृत व्याडिः आत्मा आत्मा इति अमरः अमृतः इति। यथा महाभारते इन्द्रियेभ्यः परा ह्यर्थाः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तादमृतः परः अमृतान् न परं किंचित् सा काष्ठा सा परागतिः इति महाभारते आगच्छति। भगवद्गीतायामपि एतादृशम् आगच्छति। इंद्रियेभ्यः परा ह्यर्थाः इंद्रियों से अर्थ महान है। तत्र अर्थाः के सन्ति इंद्रियार्थाः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः मन से भी पीछे बुद्धि है। बुद्धेरात्मा महान परः बुद्धि से भी परम आत्मा वही है। आत्मा महान परः महतः परम अव्यक्तम अव्यक्तात् महान से बुद्धेरात्मा महान परः महतः परम अव्यक्तम अव्यक्तात् अमृतः परः अव्यक्त से अमृत परम है। अमृतान् न परम किंचित सा काष्ठा सा परागति वही परम गति है। सूर्यः इत्यपि अस्ति। सुरपतिरिन्द्रः सुरपतिः इन्द्रः अमृतः इति विष्णोः सहस्रनाम मध्ये परिगणितः नाम भेदः। विष्णु सहस्रनाम में परिगणित एक नाम भेद है। मरण
मरणरहिते मरणरहिते इति किमपि अस्ति, यथा अमृते जारजः कुण्डः इत्यमरः। एवम् अमृतस्य विषये एतत् सर्वम् आगच्छति। अमृतं, मोक्षः, मोक्षस्य अपि एवं तत्र अमृतम् इति शब्दं सुधा, पीयूष अमृतं सुधा इति एवम् अस्ति। व्योमयानं विमानो स्त्रीनारदाद्या सुरर्षयः स्यात्सुधर्मा देवसभा पीयूषममृतं सुधा देवः देवः इति खाद्यं देवः इति अस्ति। मोक्षधीर्ज्ञान मन्यत्र विज्ञानं शिल्पशास्त्रयोः मुक्तिः कैवल्यनिर्माण श्रेयो श्रेयसामृतम्। अस्तु, अमृतम् इति विषये एवं ध्वनि न श्रूयते। अस्ति। न श्रूयते। भवतु। श्रूयते खलु? हा, इदानीं श्रूयते। यज्ञशिष्ठे द्रव्ये यज्ञ अयाते भवतु। एतत् सर्वम् अमृतम् इत्युक्ते तत्र अस्ति यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वतो विषये। अमृतं भुज्यन्ते मरणशून्ये जीविते अमृते जरजः कुण्डः जारजः कुण्डः अमरः अपाम सोमममृता अभूत् इति श्रुतिः। मरणञ्चात्र अभूत संप्लवस्थान अमृतत्वं हि भाष्यते। अभूत संप्लवस्थानम् अमृतत्वं हि भाष्यते इति विष्णुपुराणे। सम्यक् न ज्ञायते, अतः अग्रे गच्छामि। उक्तं महाकल्पावस्थायित्वं देवानामपि तथैव मृतत्वं देवान् तथैवामृतत्वं कार्यात्यये तदध्यक्षेण सहातः परमाम्नायात्। भवतु। अमृतः शाश्वतः इति एकं नाम पश्यामि। शश्वद्भवं शाश्वतम् इति प्रायशः शश्वद्भवं शाश्वतं शाश्वत नित्यम् इति अमरकोशः। यथा रामायणे मा निषाद प्रतिष्ठान्त्वम् अगमः शाश्वती समा शाश्वतीः तादृश अप्रतिष्ठां गच्छतु इति। शाश्वतं देवपूजादि विप्रदानञ्च शाश्वतम्। ओहो, तत्र परिभाषिक शाश्वतं यथा पारिभाषिक शाश्वतं यथा शाश्वतं देवपूजादि विप्रदानञ्च शाश्वतं शाश्वतं सगुणा विद्याः सुहृन्मित्रञ्च शाश्वतं सगुणा विद्या विद्याः शाश्वतं सुहृन्मित्रञ्च शाश्वतम् इति गरुडे नीतिसागरे अध्यायः एवमस्ति। शाश्वतः वेदव्यासः इति उच्यते। शाश्वतः इति शब्दरत्नावलिः। शिवः यथा महाभारते प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः शाश्वत नित्यं समानार्थः शाश्वत ध्रुव नित्य सदातन सनातन निज सना इत्येवमादि अस्ति। सततो नित्ये अमरः स्त्रिया एटर्नल
perpetual एवं इत्यादि शाश्वत इति विषये अस्ति। अमृतः शाश्वतस्थाणुः, शाश्वतस्थाणुः, स्थाणुः इति एकवारं पश्यामि। प्रायः पूर्वे अपि आगतं खलु स्थाणु। मम समीपे इदानीं पुस्तकं नास्ति। अधुना किमस्ति? स्थाणुः पुल्लिङ्गे तिष्ठति इति स्थाणुः, तिष्ठति इति स्थाणुः, स्था धातुः शिवः इति अत्र अमरकोशे अस्ति। यथा रघुः स्थाणुदग्धवपुषस्तपोवन, स्थाणुदग्धवपुषस्तपोवनं प्राप्य दाशरथि रात्तकार्मुखः विग्रहेण विग्रहेण मदनस्य चारुणा सोऽभवत् प्रतिनिधिर्न कर्मणा। तन्नाम कारणं यथा समुतिष्ठन् जलात्तस्मात् प्रजास्ताः सृष्टवानहं ततोऽहं ताः प्रजाः दृष्ट्वा रहिता एव तेजसा। तन्नाम करणं यथा, उसका नामकरण ऐसा हुआ स्थाणुः इति शिवस्य। समुत्तिष्ठन् जलात् तस्मात्, पानी से उठकर, प्रजास्ता सृष्टवान हम, प्रजाओं को मैंने सृष्टि किया। ततोहम ताः प्रजाः दृष्ट्वा, तब उन प्रजाओं को देखकर, दृष्ट्वा रहिता एव तेजसा, तेजोहीन प्रजाओं को देखकर, क्रोधेन महता युक्तो, क्रोध से युक्त होकर, लिंगम त्याक्षिपत, लिंगम उत्पाट्य उठाकर फेंक दिया। उत्क्षिप्तम सरसो मध्ये ऊर्ध्वमेव यदा स्थितम, उत्क्षिप्तम जो फेंका गया है वो पानी में ऊर्ध्व हो गया। तदा प्रभृति लोकेषु स्थाणुरित्येव विश्रुतम, तब से वो पानी में ऊर्ध्व होकर खड़ा हो गया। तब तदेव तत्र स्थाणुः इत्येवं विश्रुतम् इति उच्यते। इत्युक्ते इति पर्वतः वा? वामनपुराणे इति। पर्वतः एवं वा? पर्वतः नास्ति, पर्वतः पर्वतः इत्यपि अस्ति स्थाणुः इति। ब्रह्मा इत्यपि यथा महाभारते यस्मात् पितामहो जज्ञे प्रभुरेकः प्रजापतिः, ब्रह्मा सुरगुरुस्थाणुः, स्थाणुर्मनुः परमेष्ट्यथा कीलः इति मेदिनी। कीलः जीवक गंधद्रव्यम, जीवके जीवनो जीवो निधिः स्थाणुः। पुल्लिंगे निशाख वृक्षः, शाखा के बिना जो वृक्ष है उसको स्थाणु कहते हैं। मुंडा इत्युक्ते तत्सर्वं पतितम् अस्ति, केवलं वृक्षः अस्ति, शाखा नास्ति। मुंडा गच्छ इति, गाछ इति भाषा। देवी भागवते छायाया मातपे चेव चेव समदर्शी महातपाः ध्यानं कृत्वा तथैकान्ते स्थितस्थाणुरिवाचलः। तत्पर्ययः तात्पर्यः पर्यायः ध्रुवः, ध्रुवः इत्यपि अस्ति स्थाणुः शब्दस्य अर्थः। शङ्कुः इत्यमरः, अशाखवृक्षः इति जटाधरः, अस्त्रभेदः इति नीलकण्ठः। एक अस्त्रभेदः स्थाणु नाम अस्त्रभेदः अस्ति। स्थाणुः स्थिरः इति धरणी, यथा विष्णुपुराणे अव्ययञ्च व्ययञ्चैव
यदिदं स्थाणुजङ्गमम् अव्ययञ्च व्ययञ्चैव यदिदं स्थाणुजङ्गमं जङ्गमम् इत्युक्ते चलं स्थाणुः इत्युक्ते अचलं तत् ससर्ज तदा ब्रह्म भगवान् आदिकृत् विभुः इति भगवान् आदिकृत् विभुः ब्रह्मा इति शब्दः अपि विष्णोः अस्ति वर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः इति एकः श्लोकः विष्णु सहस्रनामे भवतु एतत् स्थाणुः शश्वत् स्थाणुः वरारोहः सर्वदा वरमेव आरोहणं वरम तस्य आरोहे भवति तस्य अंके भवति जिसके गोद में अच्छा ही होता है अच्छा ही रहता है महातपः महत्सृज्य महत्सृज्य विषयं तपो ज्ञानम् अस्य इति महाज्ञानमयं तत्र यस्य ज्ञानमयं तपः ज्ञानं यस्य अस्ति तादृशः इति अस्ति भवतु अत्र समापयामि अद्य पुनः चर्चाम् अनुवर्तयामि आम् कृष्णार्पणमस्तु कायेन धन्यवादः वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीकृष्णार्पणमस्तु धन्यवादः।